आदिदेव नमोस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमोस्तुभ्यं प्रभाकर नमोऽस्तुते सप्तस्वरतमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुत्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसाङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं विश्वेशं विश्वकर्तारं महातेजस्प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षद महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् अमिषं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेद् रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि ये त्यजन्ति रवेर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं च गच्छति। ఇది సూర్యాష్టకం సంపూర్ణం।